ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमः। मगलचर्ल वेणुगोपाल दत्तात्रेय नमः। ॐ श्रीललितादेव्यै नमः। ॐ श्री राजश्यामलादेवतायै नमः। श्री श्यामला स्तोत्रम्। जय मातर्विशालाक्षी जय संगीतमातृके जय मातंगी चंडाली गृहीत मधुपात्रके। नमस्तेस्तु महादेवी नमो भगवतीश्वरी नमस्तेस्तु जगन्माता जय शंकरवल्लभे। जय त्वं श्यामले देवी सुखश्यामे नमोऽस्तु ते। महाश्यामे महारामे जय सर्वमनोहरे। जय नीलोत्पलप्रख्ये जय सर्ववशङ्करी जय त्वजात्वसंस्तुत्ये लघुश्यामे नमोऽस्तु ते। नमो नमस्ते रक्ताक्षी जय त्वं मदशालिनी जय मातर्महालक्ष्मी वागीश्वरी नमोऽस्तु ते। नम इन्द्रादिसंस्तुत्ये नमो ब्रह्मादिपूजिते नमो मरकतप्रख्ये शङ्खकुण्डलशोभिते। जय त्वं जगदीशानि लोकमोहिनि ते नमः। नमस्तेस्तु महाकृष्णे नमो विश्वेशवल्लभे। महेश्वरी नमस्तेस्तु नीलाम्बरसमन्विते। नमः कल्याणि कृष्णाङ्गी नमस्ते परमेश्वरी। महादेव प्रियकरी नमः सर्ववशङ्करी। महासौभाग्यदे नृणां कदम्बवनवासिनी। जय सङ्गीतरसिके वीणाहस्ते नमोऽस्तु ते। जनमोहिनि वन्दे त्वां ब्रह्मविष्णुशिवात्मिके। वाग्वादिनि नमस्तुभ्यं सर्वविद्याप्रदे नमः। नमस्ते कुलदेवेशी नमो नारीवशङ्करी। अणिमादिगुणाधारे जय नीलाद्रिसन्निभे। शङ्खपद्मादिसंयुक्ते सिद्धिदे त्वां भजाम्यहं। जय त्वं वरभूषाङ्गी वराङ्गीं त्वां भजाम्यहं। देवीं वन्दे योगिवन्द्ये जय लोकवशङ्करी। अर्वालङ्कारसंयुक्ते नमस्तुभ्यं निधीश्वरी। सर्गपालनसंहार हेतुभूते सनातनी। जय मातङ्गतनये जय नीलोत्पलप्रभे। भजे शक्रादिवन्द्ये त्वां जय त्वं भुवनेश्वरी। जय त्वं सर्वभक्तानां सकलाभीष्टदायिनी। जय त्वं सर्वभद्राङ्गी। भक्ता भक्ता अशुभ विनाशिनी भक्ता शुभ विनाशिनी। महाविद्ये नमस्तुभ्यं सिद्धलक्ष्मी नमोऽस्तु ते। ब्रह्म विष्णु शिवस्तुत्ये भक्तानां सर्वकामदे। मातङ्गीश्वरवन्द्ये त्वां प्रसीद मम सर्वदा। इत्येतच्छ्यामला स्तोत्रं सर्वकामसमृद्धिदं। उदात्मा। प्रजपेद्यस्तु नित्यमेकाग्रमानसः स लभेत् सकलान् कामान् वशीकुर्याज्जगत्त्रयं शीघ्रं दासा भवन्त्यस्य देवायोगीश्वरादयः रम्भोर्वस्याद्यप्सरसाम् अव्ययो मदनो भवेत् नृपाश्च मत्या सर्वेस्य सदा दासा भवन्ति लभेदष्टगुणैश्वर्यं दारिद्र्येण विमुच्यते अङ्कादिनिधयो द्वास्था तान्नेद्यां पर्युपासते वाचस्ते सर्वशास्त्राणि सर्ववेद्यानि भवेत् विमुक्तः सकलापद्भिः लभे सम्पत्तिमुत्तमां महापापोपपापौघैः सशीघ्रमुच्यते नरः जाति स्मरत्वमाप्नोति ब्रह्मज्ञानमनुत्तमं सदाशिवत्वमाप्नोति सोऽन्ते नात्र विचारणा इति श्रीश्यामलास्तोत्रं सम्पूर्णम्। ॐ श्यामलादेव्यै नमः। अध श्रीश्यामला कवचम्। श्रीदेव्युवाच साधु साधु महादेव कथयस्व महेश्वर येन सम्पद्विधानेन साधकानां जयप्रदं विना जपं विना होमं विना मन्त्रं विना नुतिं यस्य स्मरणमात्रेण साधको धरणीपतिः। श्रीभैरव उवाच शृणु देवि प्रवक्ष्यामि मातङ्गी कवचं परं गोपनीयं प्रयत्नेन मौनेन जपमाचरेत् मातङ्गी कवचं दिव्यं सर्वरक्षाकरं नृणां कवित्वं च महत्त्वं च गजवादिसुतादयः सुभदं सुखदं नित्यमणिमाधिप्रदायकं ब्रह्म विष्णु महेशानां तेषामाद्या माहेश्वरी श्लोकार्धं श्लोकमेकं वा यस्तु सम्यक् पठेन्नरः तस्य हस्ते सदैवास्ते राज्यलक्ष्मी न संशयः। तादश्यामलां ध्यायन् कमलासनसंस्थितः योनिमुद्रां करे बद्ध्वा शक्तिध्यानपरायणः कवचं तु पठेद्यस्तु तस्य स्युः सर्वसम्पदः पुत्रपौत्रादिसम्पत्तिरन्ते मुक्तिश्च शाश्वती। ब्रह्मरन्ध्रं सदा पायात् श्यामला मन्त्रनायिका ललाटं रक्षतां नित्यां कदम्बेशी सदा मम भ्रुवोपायश्च सुमुखी अव्यान्नेत्रे च वैनकी वीणावती नासिकाञ्च मुखं रक्षतु मन्त्रिणी अङ्गीतयोगिनी दन्तान् अव्यादोष्टौ सुखप्रिया सुभगं पातु मे श्यामा जिह्वां पायान् महेश्वरी कर्णौ देवी स्तनौ काले पातु कात्यायनी मुखं नीपप्रिया सदा रक्षे उदरं मम सर्वदा प्रियङ्करी प्रियव्यापी नाभिं रक्षतु मुद्रिणी स्कन्धौ रक्षतु सर्वाणि भुजौ मे पातु मोहिनी कटिं पातु प्रधानेशी पातु पादौ च पुष्पिणी आपादमस्तकं श्यामा पूर्वे रक्षतु पुष्टिदाम् उत्तरे त्रिपुरा रक्षेत् विद्या रक्षतु पश्चिमे विजया दक्षिणे पातु मेधा रक्षतु चानले राज्ञा रक्षतु नैऋत्यां वायव्यां शुभलक्षणाम् ईशान्यां रक्षताद्देवी मातङ्गी शुभकारिणी ऊर्ध्वं पातु सदा देवी देवानां हितकारिणी। पाताले पातु मां नित्या नित्या वासुकी विश्वरूपिणी अकारादिक्षकारान्तमातृकारूपधारिणी आपादमस्तकं पायादष्टमातृस्वरूपिणी अवर्गसंभव ब्राह्मी मुखं रक्षतु सर्वदा कवर्गस्तातु माहेशी पातु दक्षभुजं तथा चवर्गस्तातु कौमारी पायान्मी वामकम्बुजं दक्षपादं समाश्रित्य टवर्गं पातु वैष्णवी तवर्गजन्मा पावाराहि पायान्मी वामपादकं तथापवर्गजेन्द्राणि पार्श्वादीन् पातु सर्वदा यवर्गस्तातु चामुण्डा वृद्धोर्मूले च मे तथा हृदादिपाणिपादान्ता जठराननसंज्ञिकं चण्डिका च रक्षतां मम सर्वदा विशुद्धं कण्ठमूलं तु रक्षतां षोडशस्वराः ककारादिष्ठकारान्ता द्वादशार्णं हृदम्बुजं मणिपूरं धादिपां धादिपान्त दशवर्णस्वरूपिणी वादिष्ठानं तु षट्पत्रं पत्रम्बुवादिलान्तस्वरूपिणी वादिशान्तस्वरूपाव्यान्मूलाधारं चतुर्दलं हंसार्णमाज्ञाद्विदलं भ्रुवोर्मध्यं सदावतु अकारादिक्षकारान्ता मातृका बीजरूपिणी मातङ्गी मां सदा रक्षेदापादतलमस्तकम् इमं मन्त्रं समुद्धार्य धारयेद्वामके भुजे कण्ठे वा धारयेद्यस्तु स वै देवो महेश्वरः। तं दृष्ट्वा देवता सर्वा प्रणमन्ति सुदूरतः तस्य तेजप्रभावेन सम्यग्गन्तुं न शक्यते। इन्द्रादीनां लभे सत्यां भूपतिर्वशगो भवेत् वाक्सिद्धिर्जायते तस्य अणिमाद्यस्य सिद्धयः अज्ञात्वा कवचं देव्याः श्यामलां यो जपेन्नरः तस्यावश्यं तु सा देवी योगिनी भक्षयेत्तनुम्। इह लोके सदा दुःखम् अतो दुःखे भविष्यति जन्मकोटि सदा मूको मन्त्रसिद्धिर्न विद्यते। गुरुपादौ नमस्कृत्य यथा मन्त्रं भवेत् सुधीः तथा तु कवचं देव्याः सफलं गुरुसेवया। इह लोके नृपो भूत्वा पठेन्मुक्तो भविष्यति बोधयेत् परशिष्याय दुर्जनाय सुरेश्वरी निन्दकाय कुशीलाय शक्तिहिंसापराय च यो ददाति न सिद्ध्येत मातङ्गे कवचं शुभं न देयं सर्वदा भद्रे प्राणैकण्ठगतैरपि गोप्याद्गोप्यतरं गोप्यं गुह्याद्गुह्यतमं महत् तद्याद्गुरुशिष्याय गुरुभक्तिपराय च शिवे नष्टे गुरुस्त्राता गुरौ नष्टे न कश्चन इति श्रीशक्तितन्त्रमहार्णवे श्रीश्यामला कवचं सम्पूर्णं। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। स्वस्ति।